दर्शाय नमः ॐ दुर्विधाहि नमः ॐ दक्षाय नमः ॐ दर्पणशोभिदाय नमः य नमः ॐ दानशीराय नमः ॐ देवादशाक्षराय नमः ॐ दविजाय नमः ॐ दष् कर्माय नमः ॐ दविश्वपङ्गाय नमः ॐ नासनाय नमः ॐ दशुकेश्वराय नमः य नमः ॐ दिव्याय नमः ॐ दिव्यकृगाय नमः ॐ तमाय नमः ॐ जीर्घ काय नमः ॐ दीर्घबिवे नमः ॐ दीर्घतिष्ठये नमः ॐ देवस्पदये नमः ॐ तण्डाय नमः तमयित्रे नमः ॐ दद्वाय नमः ॐ देवसिंहाय नमः ॐ त्रिभृग्राय नमः लापाय नमः ॐ दुर्गमाय नमः ॐ दीप्ताय नमः ॐ दृक्षोक्षयाय नमः ॐ दिव्यमण् नाय नमः ॐ तरोत्तरकाय नमः ॐ दोगत्नाय नमः ॐ दुरारिनाय नमः शां बदये नमः ॐ दुर्जयाय नमः ॐ देवसिय नमः ॐ दुर्जेशाय नमः माय नमः ॐ तम्बाय नमः ॐ तृक्ताय नमः ॐ देवरक्षये नमः ॐ दै य नमः ॐ दैवसिन्दहाय नमः ॐ दुरन्धराय नमः ॐ धर्मपराय नमः न्दाय नमः ॐ गिरिवर्तनाय नमः ॐ धर्मेशाय नमः ॐ धर्मसाक्षिण्याय नमः ॐ न्ने नमः ॐमःपरायणाय नमः ॐ धनादक्षाय नमः धनये नमः नमः ॐ दोदगिर्विषाय नमः ॐ धर्मसुरवे नमः ॐ धर्मसराय नमः ॐ धर्मकृ नमः कर्मविते नमः ॐ त्रिवाय नमः ॐ तात्रैर् नमः ॐ धीमदे नमः कर्मसारिणि नमः ॐ यत्याय नमः ॐ दुर्याय नमः ॐ त्रिवृताय नमः ॐ नित्यरुक्ताय नमः ॐ निजलात्माकाय नमः ॐ निरवत्याय नमः ॐ निरागराय नमः ॐ निष्कलाङ्गाय नमः ॐ निरञ्जाय नमः ॐ निर्ममाय नमः ॐ निरन्द्राय नमः निर्मोहाय नमः ॐ निर्भद्रवाय नमः ॐ नित्यानन्दाय नमः ॐ निराजङ्गाय नमः प्रबञ्जदाय नमः ॐ निरामायाय नमः ॐ निरवद्याय नमः ॐ निहाय नमः य नमः निर्मलात्मगाय नमः निर्जारेषाय नमः ॐ निषङ्गाय नमः ॐ निगमस्तुय नमः 간다카야 நம하 옴 니라람파야 நம하 옴 નિસ્પัต્યૌહાય નમહ 옴 નિજોદ્భవાય નમહ 옴 નિત્યાય नमः ॐ नित्यकल्याणाय नमः ॐ निर्वेगपालय नमः ॐ नेतिने नमः ॐ निदैय नमः ॐ नैगरूपाय नमः ॐ नदी सदाय नमः ॐ भुरिन्दखारमनाय नमः